भारभृत्कथितो योगी भारभृत्कथितो योगी योगीश सर्वकामदः योगीश सर्वकामदः आश्रमश्रमणक्षामः आश्रमक्षमणक्षामः सुपर्णो वायुवाहनः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः दण्डो दमयिता दमः अपराजितः सर्वसहो अपराजितः सर्वसहो नियन्ता नियमो यमः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्त्व सत्यः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः सत्यधर्मपरायणः अभिप्रायप्रियार्होर्हः अभिप्रायप्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः विहाय सगतिर्ज्योतिः सुरुचिर्हृतभुग्विभुः सुरुचिर्हृतभुग्विभुः रविर्विरोचनः सूर्यः रविर्विरोचनः सूर्यः सविता रविलोचनः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः सुखदो नैकजोग्रजः अनिर्विण्णः सदा महर्षि अनिर्विण्णः सदा महर्षि लोकादिष्टानमद्भुतः लोकादिष्टानमद्भुतः हरिः ओम्।